कार्यक्रमः आसीत् अतिशोभनम् अतिशोभनः कार्यक्रमः सामान्यः कार्यक्रमः। अहं त्रयं वदामि, यः सामान्यः कार्यक्रमः हस्तमुपरि करोति, शोभनः इति हस्तमुपरि करोति, अतिशोभनः इति हस्तमुपरि करोति। अतिशोभनः कार्यक्रमः अच्छा लोकतन्त्रमस्ति। मध्यमः कार्यक्रमः न कोऽपि मध्यमः न अधमः कार्यक्रमः न शोभनः कार्यक्रमः न तर्हि समग्रे समग्राय अभिनन्दनानि। सुरेश महोदयस्य महात्यर्थः संवत्सरा वाराणसीમાં હું અને મારી પત્ની ચેતના બંને જણ અધ્યક્ષ સાહેબની સૂચના જેવી આવે મને શ્રદ્ધા છે, વિશ્વાસ છે કે તમે અમારું જે આ કાર્ય છે એ કાર્યને વેગવંતુ બનાવવાનો પ્રયત્ન કરશો. ગુજરાત રાજ્ય સંસ્કૃત બોર્ડના પ્રથમ અધ્યક્ષ તરીકે જયશંકર રાવલ સાહેબ, ઉપાધ્યક્ષ તરીકે નંદકિશોર મહેતા સાહેબની વરણી થઈ છે અને ગુજરાત રાજ્ય સંસ્કૃત બોર્ડ એની રીતે ખૂબ સારા કાર્યક્રમો કરી રહ્યું છે. માધ્યમિક અને ઉચ્ચતર માધ્યમિક શાળામાં શિક્ષકોનો કાર્યક્રમોમાં અમે કાર્યક્રમો પૂર્ણ કરેલ છે અને આગામી દિવસોમાં અમે સંસ્કૃત શિક્ષક કાર્યશાળા પ્રાથમિક શાળા શિક્ષકો માટે લઈ રહ્યા છીએ. માધ્યમિક શાળાના શિક્ષકોમાં 6500 થી 7000 શિક્ષકો અમારા સાથે જોડાયા હતા. હવે અમે ભાષા શિક્ષકોને જોડવા જઈ રહ્યા છીએ. मतलब કે ગુજરાતના 30000 ભાષા શિક્ષકો સુધી આ કામગીરી થશે. જો આ 30000 શિક્ષકો આપણી સાથે જોડાઈ જાય તો આપણું સંસ્કૃત ભારતીનું જે કામ છે એ કામ વેગવંતુ થઈ શકે. કારણ કે આ ભાષા શિક્ષકો ગુજરાતના પૂરેપૂરે 6.5 કરોડ લોકો સુધી આ મેસેજ પહોંચાડી શકે. કારણ કે સંસ્કૃત બોર્ડનો ઉદ્દેશ ટાર્ગેટ જો 6.5 કરોડ લોકો છે. તો એમાં તમારા સૌનો સહયોગ મળશે એવી અપેક્ષા છે. અને હવે જ્યારે આપણે કાર્યક્રમો કરીએ ત્યારે મને કાલે હું એટલો ખુશ થઈ ગયો આ સંસ્કૃત પ્રદર્શની જોઈએ. એટલું પ્રસન્ન થઈ ગયો છું કે જો આ સંસ્કૃત પ્રદર્શની જો આપણે સંસ્કૃત શિક્ષક કાર્યશાળા દરમિયાન જો આપણે ભણીએ તો બધાના મગજની અંદર ખ્યાલ આવી જાય અને એ રીતે આપણી ભાષા સમૃદ્ધિ થાય અને એ રીતે આપણે કામ કરી શકીએ. તો અમારી અપેક્ષા એ છે કે જ્યારે સંસ્કૃત શિક્ષક કાર્યશાળા કરીએ ત્યારે સંસ્કૃત ભારતીના કાર્યકર્તાઓ એક કાર્યક્રમમાં આજુબાજુ રહે. તો વધારે ન કહેતા હું અમે લોકો સંસ્કૃત ભારતીની સાથે છીએ અને તમારે અમારી કોઈ પણ મદદની જરૂર હોય लाइव आसीत् देशे सर्वत्र सूचना जाता कोरोना वर्धमान अस्ति अतः वयं सर्वे मुखावरणं धृत्वा एव इदानीं परिसरे अन्यत्र सर्व अटामः तस्य गाइडलाइन अस्ति तस्य पालनं वयं सर्वे कुर्मः. येषां सकाशे मुखावरणं नास्ति ते कार्यालयतः स्वीकर्तुं शक्नुवन्ति किन्तु वयं सर्वे मुखावरणं धरामः. इदानीं रघुराम अस्माकम् अत्र व्यवस्था इत्यस्य महाप्रबन्धकः रघुरामजी अस्ति. महोदयः नडियाद विभागस्य संयोजकः अपि अस्ति. वस्तुतः एतादृशे कार्यक्रमे प्रबन्धकानां बहु आवश्यकता वर्तते. तो महोदयः स्वस्य विद्यालयस्य एवं अस्माकं नन्दकिशोर महाभागः स्वस्य पाठशालातः सर्वान् छात्रान् नीत्वा अत्र आगतवन्तः. अतः एव वयं सम्यक्तया अत्र अस्माकं सर्वाः व्यवस्था भवन्ति. तो एतद्विषये रघुरामजी अनन्तरं तेषां सह महोदयस्य सह धीरेन्द्र मिश्रा एवं शंकर भाई जोशी सह प्रबन्धकरूपेण अस्ति. तो प्रबन्धकानां सामान्य परिचयं नमस्कार. अस्माकं विद्यालयस्य एवं राजकीय संस्कृत पाठशाला आगताः सर्वे
एतत् सभामण्डपे आगच्छति उपरि सर्वेषां वद उपरि अग्रे स्माइल मस्ती फोटो एकदम मस्ती फोटो एवं कुर्वन्तु सर्वे मस्ती फोटो एकदम जय तु जय तु वदतु वदतु भारत माता की भारत माता की वाह એ 3 વર્ષની યોજના છે એનું આપણે ચિંતન કરવાનું છે અને પછી પ્રારંભ કરવાનો છે એટલે પહેલા આણંદ નડિયાદ વિભાગથી આપણે શરૂ કરીએ અધ્યક્ષ અને ખૂબ આપણા જુદા सर्वेभ्यो नमो नमः। शंकरः जोशी क्रीडा जनपदस्य सह संयोजकत्वेन कार्यं करोमि वृत्तालये निवसामि। धन्यवादः। अपेक्षा रूपेण वयं पश्यामः चेत् अस्माकम् एकं भवति यद् त्रिवार्षिककार्यक्रमः भवति यथा वयम् अस्मिन् प्रान्तसम्मेलने उपविशामः चिन्तनं कुर्मः अग्रिमप्रान्तसम्मेलने वयं कुत्र प्राप्नुमः सर्वेषाम् एकं लक्ष्यं भवति दिशा भवति कि वयम् इतः परं वर्षत्रयानन्तरं वयं यदा मिलामः चेत् वयं कुत्र यथा गान्धीनगरे वयं उपविष्टाः आसन् कोल्वाडा तर्हि तस्मिन् समये एका परिकल्पना कृता अनन्तरम् अधुना वयं पश्यामः वयं कुत्र स्मः इति अधुनापि वयम् एकां कल्पनां कुर्मः आगामि वर्षत्रये वयं कुत्र स्मः किम् अवधानं भवति अनन्तरम् अस्माकं समर्पणं वर्षे एकवारम् अस्माकं समर्पणं कृत्वा अनन्तरं तादृशः ज्येष्ठाः अथवा तो अनुभवी कार्यकर्ता अस्ति तर्हि 10 निमेष 15 निमेष तस्य आशीर्वचनं तादृशं किमपि अनन्तरम् 1 घण्टा अथवा तो सार्ध 1 घण्टात्मकं कार्यक्रमः एकस्य एव मार्गदर्शनं सर्वे 5 निमेषद्वयं वदन्ति तथा नास्ति तस्मिन् दिने किं विवाहः बहु भवन्ति सर्वत्र अतः 1 घण्टापर्यन्तमेव केवलं मेलनमपि भवति सर्वतया पूजनमपि अनन्तरं किम् अस्ति इदानीमेव चैत्रमासे एप्रिल् मासे कदा अस्ति वै दिनाङ्कः कदा अस्ति फेब्रुवरी 5 दिनाङ्के 5 फेब्रुवरी 5 फेब्रुवरी सर्वे लिखन्तु इदानीं 5 फेब्रुवरी वासरः कः किमस्ति लिखन्ति तर्हि भवति सूच्यां समयः कदा गोपालः गान्धीनगरे वसामि संस्कृतगौरवपरीक्षा प्रान्तसंयोजकः इति उत्तरदायित्वम् अध्यापकः अस्मि। मम नाम भावप्रकाशः गान्धी। अहं सर्वकारीयविनयन महाविद्यालये प्राध्यापकः अस्मि।
गान्धीनगरे निवासः गान्धीनगर विभाग संयोजकरूपेण मम उत्तरदायित्वम् अस्ति। मम नाम चेतना जोशी, अहम गांधीनगर वसामि गृहिणी अहम परिचय। मम नाम पुलकित जोशी, अहम नायब जिल्ला प्राथमिक शिक्षणाधिकारी रूपेण कार्यं करोमि। तदुपरांत मददनीश अधिकारी गुजरात राज्य संस्कृत बोर्ड रूपेण अपि कार्यं करोमि। अहम गांधीनगर नगरे वसामि। अहम संस्कृत भारती कार्यकर्ता रूपेण कार्यं करोमि। बहु सम्यक्, उत्तमम्। इदानीं संवादशाला दृश्यते। सत्यं संवादशालां काशीं द्वौ अपि लक्ष्मीनारायण तत्र गत्वा आगतवान्। तत्र 15 दिनानि यावत् इदानीम् आरम्भः। ઘણા તો હસતા નથી, સ્માઇલ નથી. આ બાળક કેટલું હશે સરસ મજાનું. સ્માઇલ કરો બધા. જોરદાર ફોટો આવ્યો ખરેખર. અદ્ભુત. તમે જોજો આ ફોટો.
પગ નીચે એમ લાંબા નહીં કરો. વાહ સ્માઈલ કરો બધા જોરદાર. એક છે ને વાતો કરો ખાલી કેમ છો આમ છે તો જે મળો એટલે પ્રચારનું બરાબર ઉપાડ્યું છે બસ વાતો કરો વાતો. ઓરિજિનલ એક્ટિંગ લાગે હવે તમારી. ના સહજ ફોટો આવશે. તમે જોજો આ ફોટો કેટલો જોરદાર આવશે. બસ બસ આમ ફરીથી ક્યારે છે બહુ સરસ બહુ સરસ. ભાઈ તમે કઈ વાતો નથી કરતા બરાબર જોઈને. ચાલો રેડી? યસ યસ યસ. નહીં તમારા ઓરિજિનલ સ્વરૂપમાં આવી જાઓ. અરે હવે છે ને નારો નથી બોલાવવાનો, ખાલી બોલાવતા ને એવું એક્શન કરવાનું, કારણ કે બધા થોડા ઊભા થઈ જાય. ચાલો વદતું વદતું પઠતું પઠ ઊંચો હાથ જ રાખો, હાથ ઊંચા જ રાખો, નીચે નહીં કરો, પાડો. અને આ એ તે જોરદાર આડું છે. અનંત અત્ર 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 ધ્યાનમ માસ્તુ, અત્ર ધ્યાનમ અસ્તુ, અત્ર. એક મિનિટ. અમુક લોકો વાતો ન કરતા તમને જોવે છે. તમે વાતો કરો ને હું તો થોડી વાતો કરો ને. હા હા વાર્તાલાપं कुर्वन्तु संस्कृतेन. बस कुर्मः भवन्तः वार्तालापं ओके सम्यक्. इदानीं वदतु वदतु जयतु जयतु. बस हस्त एवं एवं नास्तो केवो હતો? वार्तालापं कुर्वन्तु. मम सुरत ओके. હવે સૂત્રો કરવા નથી, ખાલી ઉચ્ચાર. बापूनगर इत्यस्य कोऽपि स्वीकरोति? कुत्र बापूनगरे? अहं तत्र न भवामि, किन्तु वार्तापूर्ता सूचयामि. तत्र यदि अन्यजनाः भवन्ति भविष्यन्ति तर्हि अहं वदामि. अशोक अस्तु बापूनगरे इत्यस्य अस्तु. अच्छा, एकः अन्तिमः विषयः अस्ति. एकः विषयः अन्तिमः विषयः अस्ति. जनवरी मासे
अमरावती महानगरे सर्वत्र गुजराते जनपदेषु विभागगोष्ठी भविष्यति। तत्र मार्गदर्शनाय प्रवासिनः मार्गदर्शकाः गमिष्यन्ति। अतः अस्माकं महानगरे आशीषभाई दवे महोदयः अस्ति, भवतां प्रवासः अस्ति। भवान् जानाति न जानाति, सा कदाचित् योजना स्यात्, सूचना अस्ति। अतः विभागस्तरे अस्ति गोष्ठी, तन्नाम अस्माकम् 8 विभागाः सन्ति, तर्हि 8 विभागे अपि गोष्ठी भवति, किन्तु वयम् एकत्रिताः भवामः। तिरुभाई सर्वे एकत्रिताः भवामः विभागस्तरे। बस एवं वयमेवम् आयोजनं कुर्मः। 4 चलो भाई वो लड्डू नहीं ना खरेखर विश्व समजने में लागे शायद लड़ता नहीं काय आ भाईनी साમે જોજો એ જોશે તમે એ બધી ચિંતા એકદમ થઈ જશે તો સવારે વાતો કરો કેવું રહ્યું સંમેલન વગેરે બધું આજુબાજુવાળા સાથે વાતો કરો કેમ છે આમ જરા વાતો કરો આ ભાઈ માટે છે પછી વાતો કરો અત્યારે ચાલો જયતુ વદતુ સંસ્કૃત ભાષા હાથ નીચે નહીં લાવવા વદતુ સંસ્કૃત ભાષા પઠતુ સંસ્કૃત ભાષા अस्माकं भाषा सर्वेषां भाषा माता वदति भगिनी वदति सर्वेषां भाषा वदतु पठतु लिखतु सर्वेषां भाषा एक ज ओए भाई પેલા કાકાએ માસ્ક પહેરે કાકા અહીંયા જો હરે હે આ બાજુ બધા આ બાજુ અહીંયા ડાઉન કાકા આ બાજુ ગુરુજી આ બાજુ હવે ખાલી હાથ ઊંચા રાખો ભાઈ બસ સ્માઈલ આપો અજયભાઈ આ બાજુ चलो साहब जी चलो તમે સાહેબ ગઈ અને સાહેબ તો ફોટો चलो चल आगे तो धन्यवाद निरोला गुरुजी सतीश संस्कृतस्य प्रचारः प्रसारश्च जातः महोदय
किमर्थं महोदय किं जातं भवान् वदति एते संस्कृतस्य बहुविधं कार्यं कुर्वन्ति आं सत्यं महोदय अनुभवसिद्धाः सन्ति आं तदपि एषः प्रश्नः मम कृते बहु पीडां यच्छति भवान् एतस्य समाधानं करोतु पृच्छतु प्रश्नस्य उत्तरं राज्याश्रयः आवश्यकः सामान्यमेव चिन्तनं मां पृष्टवन्तः તમે ક્યાંના ધારાસભ્ય છો साक्षात् प्रश्नः मया उक्तम् अहं कदापि नगरपालिकायाः अपि सदस्यः न आसन् कदापि मया निर्वाचनचूटणी राजनीतिक्षेत्रमेव नास्ति अतः स्पष्टता भवेत् संस्कृत बोर्ड राज्य द्वारा शिक्षण विभाग द्वारा निर्मितं परंतु अहं राजनीतिं नास्मि राजनीति क्षेत्रतः प्रत्यक्षः स्वीकृतः नास्ति परंतु राज्यस्य द्वारा इदानीं वयं सर्वे जानीमः प्रतिजनपदम् अस्माकं माध्यमिक उच्चतरमाध्यमिकशिक्षां कार्यशाला जाता तत्र सर्वत्र संस्कृतभारती कार्यकर्तारः आगच्छेयुः उपविशेयुः तदपि अस्माभिः चिन्तितं बहुत्र हिमन्ते स्वयमपि आगतवान् तत्र भाषणं दातुमपि एवम् आहत्य शिक्षकाणां मध्ये सम्भाषणं गच्छेत् संस्कृतकार्यं गच्छेत् गौरवपरीक्षा अस्माकं कर्तव्यं गच्छेत् अनन्तरं समाजं प्रति अपि बोर्ड द्वारा अस्माभिः संस्कृतं नेतव्यमस्ति योजना अपि अग्रे अस्ति एव परन्तु सर्वमपि वयं कुर्मः संस्कृतभारती समीचीनरूपेण कदाचित् शक्यं न भवति अनया पद्धत्या अनया रीत्या अपि समाजं संस्कृतं गच्छेत् तावदेव संस्कृत बोर्ड अस्ति कार्यमस्ति तथैव चिन्तयित्वा इदानीं कार्यं प्रचलति अतः राजनीतिः एवं किमपि नास्ति तत्र अस्माभिः न गन्तव्यमेव मम तु तत्र दृष्टिः न भवति केवलं संस्कृतं बोर्ड द्वारा भवेत् एकमेव कार्यम् अन्यत् किमपि महोदय शिक्षकाः ये सुप्ताः सन्ति तेषां निद्राभङ्गः अभवत् अनेन कारणेन निश्चयेन अतः उदरे सर्वेषां पीडा अस्ति यद् अस्माभिः कदाचिदपि संस्कृतसम्भाषणं जीवने न कृतम् अनेन माध्यमेन अस्माभिः किमपि संस्कृतसम्भाषणं संस्कृतस्य कार्यं करणीयं भविष्यति अतः एषा पीडा आसीत् अस्तु पीडायाः औषधं तु वयमेव कुर्मः चिकित्सामपि अस्माभिः करणीया अनन्तरम् औषधमपि अस्माभिः यदा हा उत्तमः प्रश्नः वाक्यद्वयेन संस्कृतभारती समाजस्य कार्यं करोति समाजपक्षतः कार्यकर्तुं कारयति परन्तु सर्वकारपक्षतः यत् कारणीयं तदर्थं सर्वकारपक्षतः एव अध्यक्षः नियुक्तः तमिति सर्वेषां ज्ञानं अत्र भावप्रकाशमहोदयस्य प्रश्नः अस्ति अहम् अन्यप्रकारेण कार्यकर्तारूपेण वक्तुम् इच्छामि 98तमे वर्षे अस्माभिः कश्चन कार्यक्रमः करणीयः आसीत् कर्णावती महानगरे 98तमे वर्षे 98तमे वर्षे अर्थात् संस्कृतभारत्याः गुजराते आरम्भः इत्येव चिन्तयन्तु भाटकस्य एकं लघु भवनमासीत् तत्र वयं विषये कार्यं कृतवन्तः संस्कृतदिनोत्सवस्य आचरणं करणीयमासीत् इदानीं धनं कुतः आनयामः इति केचन उक्तवन्तः सर्वकारस्य अमुकविभागः अस्ति अहं नाम न वदामि किञ्चित् धनं प्रयच्छति वयं युवकाः विद्यालये पठन्तः वयं दूरवाणीं कृतवन्तः महोदय वयं कार्यं कर्तुम् इच्छामः किञ्चित् धनं प्रयच्छन्तु कति रूप्यकाणि केवलं 5,000 रूप्यकाणि ते उक्तवन्तः अत्र तु अस्माकं गोष्ठी भवति भवद्भिः प्रपोजल् प्रेषणीयम् अनन्तरं सम्मतिः भवति अनन्तरं भवतां कार्यं क्रियते वयं युवकाः तथा पीडिताः कथम् एतत् सहयोगं न कुर्वन्ति अतः एतावन्ति वर्षाणि गतानि यदि इदानीं राजयोगः अस्ति तर्हि सङ्घर्षस्य कालः अपि अस्माभिः दृष्टः
तर्हि किञ्चित् राजयोगः नाम वयं कार्यकर्तारः सन्निष्ठाः संस्कृतभाषायै एव कार्यं कुर्मः तर्हि किमर्थं संस्कृत बोर्ड माध्यमेन यदि अस्माकं कार्यं सरलं भवति संस्कृत बोर्ड माध्यमेन यदि सर्वकार्ये प्रवृत्तौ अस्माकं चिन्तनमस्ति अस्माकं चिन्तनं सम्यक् अस्ति इति सर्वे अङ्गीकुर्वन्ति अस्माकं चिन्तनं संस्कृतभाषायाः प्रचारः योग्यः अस्ति सर्वे वदन्तु आं वा न अस्माकं कार्यपद्धतिः योग्या अस्ति वयम् अस्माकं समर्पणं योग्यमस्ति तर्हि एतत् सर्वं यदि सर्वकारं प्रति गच्छति तर्हि योग्यं वा अयोग्यं तर्हि का बाधा तर्हि एतत् कार्यं करणीयं वा न करणीयं तर्हि कस्यापि प्रश्नः अस्ति यत् संस्कृत बोर्ड इति कृत्वा सर्वं विलयं करोति वा तत् समस्या शक्तिः वर्धिता अथवा न्यूना जाता समाधानमस्ति बहु उत्तमः विरोधः भवति कलहः भवति तर्हि संस्थाः पीडिताः अपि भवन्ति तर्हि अत्र अर्थशून्यतायाः विषये अस्माकं सङ्घटने का व्यवस्था अस्ति इति मम मुख्यः प्रश्नः सर्वेषामपि प्रश्नः स्यात् उत्तमः सतीश कोऽपि एकः सिंहः गुहायां सुप्तः भवति तदानीम् अपरेण सिंहेन गुहां प्रविश्य सः वदनीयः भवति वस्तुतः पौड अर्थात् सिंहस्य गुहा अस्ति केवलम् अस्माभिः महोदयस्य प्रश्नं समीचीनमस्ति राजनीतिः अस्ति भवतः समीपे मताधिकारम् अस्ति अहं पृच्छामि महोदय भवप्रकाश महोदय भवतः समीपे मताधिकारम् अस्ति अस्ति भवतः गृहे विद्युत् आगच्छति राजकीय आश्रय कुत्र न भवति बधी जग्याએ રાજકીય આશ્રય હોય છે રાજનીતિ બધી જગ્યાએ હોય છે વિદ્યુત નીતિ છે બંધોરી નીતિ છે આપણે બધા ખબર છે સંસ્કૃત ભારતીનું કાર્ય અતિ દૈવી કાર્ય છે એ કાર્યની અંદર કોઈ જગ્યાએ રાજનીતિ નથી એટલા માટે આપણે ભેગા થયા છે કોરોના કાળની અંદર પરમિશન લેવાની હોય છે તો પણ આપણે જે તે જવાબદાર અધિકારી પાસે જવું પડતું હોય છે એટલે રાજનીતિ જે છે કોઈ પણ નીતિ છે તો એ નીતિની અંદર આપણી અંદર ભાવ ના હોવો જોઈએ સંસ્કૃતિનો ભાવ હોવો જોઈએ તો આપણે શ્રેષ્ઠ કાર્ય કરી શકીએ એટલે આ પ્રશ્ન આપણે આ જે ચર્ચા કરતી હસ્તાને છે 24 કલાકની તમે 365 દિવસ ચર્ચા કરશો તો પણ એનો જવાબ તમને નહીં મળે द्वितीयः प्रश्नः धनविषयकः प्रश्नः अस्ति रवि महोदयस्य अस्माकं न्यासस्य सचिवरूपेण मया गुरुजी स्वयं न्यासी अस्ति शान्तिभाई न्यासी अस्ति गिरीशभाई ठाकर पूर्व अध्यक्ष न्यासी अस्ति वल्लभभाई रामाणी भारत विकास परिषद तत्र तस्य क्षेत्रस्य दायित्वमस्ति तत्र न्यासी अस्ति तस्य कार्यं एतदेव सेल् ट्याक्स् इन्कम् ट्याक्स् ट्रस्ट् कार्यं तत्सर्वं तस्य कार्यम् उद्योगमेव अस्माकं तत्र महानगरस्य एकभागस्य सञ्चालकः अस्ति डॉक्टर पुरोहित सः स्वयमपि तत्र नास्ति एवं पंकजभाई शाह कक्षतः सः अपि प्रति न्यासस्य गोष्ठी प्रतिवर्षं चतुर्वारं सामान्यतया निश्चितसमये भवत्येव सामान्यतः सर्वे न्यासं तत्र आगच्छन्ति अस्माकं कार्यक्रमाणां तत्र सामान्यतः चर्चा चिन्तनं सर्वं भवति केवलं न्यासीजनाः केवलं न्यासविषये
अनन्तरं न्यासिनः धनसङ्ग्रहे तत्र सर्वे कार्यकर्ता सामान्यतः भवन्ति। द्वितीयम् अस्माकं न्यासः सर्वकारीयपद्धति अनुसारं निर्मितं सर्वमपि अस्ति। अतः प्रतिवर्षं सर्वकारद्वारा पूर्णतया ऑडिट भवति। प्रतिदिनस्य तत्र लेखनं हिसाबिका प्रतिदिनस्य तत्र भवति। पूर्णकालिकः भवतु कार्यस्य न स्वीकरणीयमेव, परन्तु ते सर्वे अपि धनदानमपि कुर्वन्ति, अनन्तरम् अस्माकं कार्यमपि पश्यन्ति। अतः पूर्णतया आर्थिकशुद्धिः अस्ति, आर्थिकशुचिता पूर्णतया अस्ति। तत्र संशयः कदापि न करणीयः। किमर्थम् एतादृशाः तत्र न्यासिनः सन्ति। अस्माकं वल्लभभाईकरणमपि गृह्णाति। अत्र एतत् सम्यक् नास्ति, एवं न लेखनीयम्, एवं एतत् सम्यक् करणीयम्, एवं न चलेत्, स्पष्टतया चालयति। अतः आर्थिकी शुचिता पूर्णतया अस्ति। वयं तत्र अस्माकं ट्रस्ट् अस्ति, सर्वमपि अस्ति, परन्तु धनदानं धनसङ्ग्रहं कथं भवति तद् भिन्नविषयः अस्ति। अस्माभिः सर्वैः तत् कार्यं करणीयं भवति। अस्माकमपि समर्पणं भवेत्। वयं तादृशाः जनपदे ये सन्ति धनदातारः, तेषां कृते तत्र गत्वा धनयाचनां कृत्वा वयं कार्यं कुर्मः चेत् इतोपि मम एकं दुःखमस्ति। एक कार्यकर्ता गोष्ठीं दातव्यम्, उत्तमकार्यकर्ता। अहं पृष्टवान्, भवान् किमर्थं किं कार्यम्? अनन्तरं तेन उक्तं, महोदय तस्मिन् समये मम कोशे भाटकस्य बस्यानस्य व्ययः कर्तुमपि धनं नास्ति। किमुक्तं? वयं तत्तु इच्छामः। अस्माकं कार्यकर्ता सामान्यकार्यकर्ता गोष्ठीम् आगच्छति, बहुविधं कार्यं करोति, प्रवासं करोति। तर्हि किमर्थं प्रवासमेव अस्माभिः दातव्यं? परन्तु एतादृशी स्थितिः इदानीमपि न आगता। तथापि मया उक्तम्, एवं कदापि न भवेत्। केवलं मम कृते भवान् दूरवाणीमेव करोतु। गोष्ठीं तु निश्चयेन अतः अस्माभिः कार्यमपि करणीयम्, अनन्तरं धनसङ्ग्रहविषये चिन्ता। पूरयित्वा अत्र आगतवन्तः, किन्तु एतादृशं बृहत् कार्यक्रमः भवति तदा वयं समाजस्य समीपं गच्छामः, वयं यत् कार्यं कुर्मः तत् दर्शयामः। अनन्तरं सर्वे जनाः अपि न जानन्ति एतादृशं कार्यं चलति। यथा गतदिने स्वामिनारायण सम्प्रदायस्य महास्वामी आसीत्, सः उक्तवान् एतादृशं कदापि मया न दृष्टम्। एतादृशाः कार्यक्रमाः तु समाजे एतेन व्याजेन वयं गच्छामः, धनसङ्ग्रहार्थं गच्छामः चेत् जनाः जानीयुः कि संस्कृतभारती किं कार्यं करोति। बहवः जनाः तादृशाः अपि भवन्ति, सम्पूर्ण तत् अधिवेशनस्य व्ययं ते दातुं शक्नुवन्ति, किन्तु वयम् एतादृशं न कुर्मः। कार्यकर्तारः सर्वे तत् एतादृशे कार्यक्रमे धनसङ्ग्रहः कुर्वन्तः सन्ति। एतत् अन्येषां मनसि अपि प्रश्नः पृच्छतु महोदय। हरि ओम्। गोपालः जयशङ्कर भाई यदा कृष्णकेशीयः आसीत् तदा आरभ्य अहं पश्यामि जितेन्द्रमहोदयस्य अपि केशः एतत् कार्यं करिष्यति एव, किन्तु बालकाः सन्ति, ते कदाचित् तादृशं वदन्ति, कदापि समयः न मिलति। सहेव आनयामि।
મારા ઘરે તો મારું ટિફિન તૈયાર હોય, કપડાની બેગ તૈયાર હોય, અને મારે તમારી સાથે આવું છે, ક્યાં જવાનું છે આપણે? એવો મારો સહયોગ મળ્યો છે. हे अबोला तत्र जगत् अत्रागतवन्तः सन्ति तेषां समस्या तादृशा परन्तु भवन्तः तत्र गमिष्यन्ति तर्हि कार्यम् उत्तमं कार्यं भवति नागतवती भवतः दुर्भाग्यमस्ति दिनत्रयं न वदिष्यति अनन्तरं तु कुत्र गच्छति चिन्ता नास्ति. गुरुजी भवान् एतावत् उक्तवान् अहम् इदानीं रहस्यं ज्ञातवान् भवान् कथं शारदा भगिनी इदानीम् आगतवती तत् पूर्वं भवान् समापितवान्. अत्र पत्नी शारदा भगिनी अपि अस्ति, ते अपि अस्ति, तो तानेव पृच्छामः चेत् वरं तत्तु योग्यम्. हरि ओम योगेश भाई प्रश्न केशव सुना अन्य प्रश्न भगिनी पृच्छतु. हरि ओम्. हस्तं दर्शयति सा भगिनी. नमो नमः. कार्यं कुर्वन्ति पाठशालाः सन्ति शास्त्राणां पाठनं करोति उत्तमं कार्यं विश्वविद्यालयस्य कार्यं करोति परन्तु अस्माकं संस्कृतभारती सङ्घटनं कार्यं करोति सर्वत्र समाजे ग्रामपर्यन्तं सर्वेषां मुखे सर्वत्र सर्वेषां संस्कृतं भवेत् एतत् अस्माकम् उद्देश्यमस्ति. अनेन उद्देश्येन ते सर्वेपि संस्था आगच्छन्ति स्वागतमस्ति. यदि तत् उद्देश्येन न मिलन्ति तर्हि तेषां कार्यं कुर्वन्ति उत्तममेव. अस्तु समाजं प्रति नेतव्यं मूलभूतं कार्यमस्ति. अतः शिक्षणमेव वयं चिन्तयितुं शक्नुमः. तर्हि विश्वविद्यालये अपि संस्कृतशिक्षणमस्ति, पाठशालासु अपि अस्ति. परन्तु यः अपि चर्चायाम् आगतम् अस्माकम् एका दृष्टिः अस्ति, संस्कृतभारत्याः सङ्घटनस्य एका दृष्टिः. सा दृष्टिः पाठशाला जगति तत्र अस्ति वा, विश्वविद्यालये भवति वा, सा दृष्टिः तत्र आनेतव्या अस्ति. अतः चतुस्रणं तत्र वयं सम्भूय कार्यं कुर्मः तदपि निश्चयेन अस्माभिः चिन्तनीयम्, अस्माभिः प्रयत्नः कृतः अस्ति. परन्तु इतः अपि तत्परमपि अधिकस्य प्रयासस्य आवश्यकता निश्चयेन अस्ति. एकमेव यथा पूर्वं दृष्टिः भवति चेत् कथं केचन अस्माकं कार्यकर्ता गुरुजी एव अस्ति, पाठशाला प्रधानान्तरे आसीत्. तदा केचन बोधिताः छात्राः तर्हि पूर्णकालिकत्वेन संस्कृतभारत्याः तैः कार्यं कृतं दृष्टिः प्राप्ता. तथैव नन्दकिशोरजी पाठशाला अस्ति, सः अपि तथैव दृष्टिदानं कृतवान्. तर्हि तथापि अस्माभिः पूर्णकालिककार्यकर्तारः छात्राः तेषु गोपालभाई स्वयमपि वर्षत्रयं यावत् 5 वर्षाणि यावत् पूर्णकालिकः आसीत्. तादृशाः बहवः कार्यकर्तारः अस्माभिः प्राप्ताः. तथैव शास्त्रीपर्यन्तं पठनं वा आचार्यपर्यन्तं अनन्तरं पुनश्च एकवर्षं यावत् वर्षद्वयम् अस्माभिः अन्यत् किमपि उद्योगविषये किमपि न चिन्तनीयं. संस्कृताय समाजं प्रति संस्कृतं केवलं संस्कृतभारत्याः एव कार्यं नास्ति. याः संस्थाः संस्कृतसंस्थाः सन्ति तासां सर्वेषां एतत् कार्यमस्ति. तर्हि एवं शास्त्रीयसङ्गीताचार्य अनन्तरं एकवर्षं यावत् वर्षद्वयं पूर्णकालिकत्वेन कार्यं कुत्रापि गत्वा कुर्यात् तादृशी दृष्टिदानं तत्रापि भवेत्. एवं सङ्कलनं कृत्वा वयं सर्वे मिलित्वा निश्चयेन तत्र कार्यं कुर्मः. उक्तमस्ति इतोपि अधिकं करणीयमस्ति, न करणीयं निश्चयेन अस्माभिः करणीयम्. अहं चिन्तयामि संस्कृत
भारती एकापि संस्था नास्ति। विश्वविद्यालयः संस्कृत भारती, संस्कृत बोर्ड संस्कृत भारती, महाविद्यालयः संस्कृत भारती, प्राइवेट संस्थानानि संस्कृत भारती। तन्नाम केवलं वयम् इदानीम् अङ्गुलीगणनां कुर्मः यत् गुजराते 20 संस्थाः सन्ति। 20 संस्थासु स्पर्धायां संस्कृत भारत्याः नाम नास्ति। कारणं संस्कृत भारती सर्वत्र अस्ति। संस्कृत भारत्याः कार्यमस्ति सङ्घटननिर्माणं, सुव्यवस्थितं कार्यं। पूर्वमेव उक्तं दृष्टि उत्तमा अस्ति, पद्धति उत्तमा अस्ति, परिणामः शोभनः अस्ति, अर्थात् सर्वत्र एषा दृष्टिः गच्छेत्, सर्वत्र एषः परिणामः भवेत्। तन्निमित्तं संस्कृत भारती कार्यं करोति। अतः भवतु नाम अग्रिमेषु दिनेषु 100 संस्थाः भविष्यन्ति, किन्तु 100 अपि संस्कृत भारत्याः आवल्यां नाम न भविष्यति। कारणं संस्कृत भारती सर्वत्र अस्ति। अत्र अध्यापकाः सन्ति। कति अध्यापकाः सन्ति पश्यन्तु। अर्थात् एते संस्कृत भारती अत्र बोर्ड सदस्याः सन्ति। कति बोर्ड सदस्याः सन्ति? महोदयः अस्ति, महोदयः अस्ति, अन्येपि सन्ति। अर्थात् संस्कृत भारती अस्ति। प्राइवेट संस्थानानि सन्ति। हस्तं पश्यन्तु। प्राइवेट संस्थानानि संस्कृत भारती अस्ति। अच्छा, गुरुकुलानि सन्ति। गुरुकुल छात्राः गुरुकुलानि सन्ति। हस्तं परिकुर्वन्तु। अत्र गुरुकुलतः आगताः निवृत्ताः दृष्टवन्तः गुरुकुल छात्राः एव स्वयं प्रबन्धकाः संस्कृत भारती। अतः संस्थानाम् आवलिषु संस्कृत भारत्याः नाम अस्ति। कारणं संस्कृत भारती सर्वत्र अस्ति। अतः संस्कृत भारत्याः लोगो अपि नास्ति। एतत्तु केवलं निर्मितमस्ति, अधिवेशन लोगो अस्ति। एषा दृष्टिः अस्ति संस्कृत भारत्याः। धन्यवादः। संस्कृत भारत्याः तु गुजरात राज्ये एकापि पाठशाला न प्रचलति। अतः संस्कृत भारत्याः पाठशाला अनुभवः नास्ति। भवान् वदतु, संस्कृत भारत्याः कापि पाठशाला प्रचलति वा इति सः प्रश्नं कृतवान्। अहं उक्तवान्, भवान् यस्यां पाठशालायां प्राचार्यः अस्माकम् अस्ति, केवलम् एषा पाठशाला न, गुजराते 45 पाठशालाः सन्ति, अस्माकं सन्ति। तर्हि भवान् कथं वक्तुं शक्नोति अनुभवः नास्ति इति? अतः सर्वाः पाठशालाः, सर्वाः महाविद्यालयाः, सर्वाः विश्वविद्यालयाः येषां हृदये संस्कृत प्रेम अस्ति, स्नेहः अस्ति, ते सर्वे अस्माकं सन्ति। अतः पृथक् किमपि नास्ति। किञ्चित् वक्तुम् इच्छामि। सर्वे अत्र कार्यकर्तारः भ्रातरः सन्ति। ते सर्वे परिवारेण सह आगच्छन्ति चेत् अस्माकं महिला विभागस्य सङ्घटनं विशालं भवति इति निवेदनमस्ति। अतः परिवारेण सह आगच्छति, अत्र आगत्य पश्यति कथमस्ति संस्कृत भारती, किं करोति, किं कार्यमस्ति, कथं सङ्घटनमस्ति चेत् गृहे कलहः एव न भवति। पुनः महिला विभागे बहवः भगिन्यानां प्रश्नाः भवति। कोऽपि अस्माकं मार्गदर्शनं कृते ज्येष्ठः भवति। यथा शारदा भगिनी अस्ति, जाह्नवी भगिनी अस्ति। नमो नमः। भवन्तः सर्वे सर्वदा निरन्तरं संस्कृत भारत्याः कार्ये निरतः, तदा आजीविका संस्कृत भारत्यां तर्हि आजीविकायाः विषयः जीवने सेवायाः कश्चन एकः कोणः तु भवति अथवा एंटरटेनमेंट सेवा। वयं दिवसे यदि अधिकाधिकं कोऽपि चिन्तयति तर्हि कर्मनिष्ठः 12 घण्टां यावत् कार्यं कर्तुं शक्नोति। अन्यथा सामान्यं तु 5 वा 6 घण्टां यावत् कार्यं करोति। तर्हि प्रश्नः एवम् अस्ति, यदि भवत्याः उत्तरमेव अस्ति, विविधेषु क्षेत्रेषु ये कार्यं कुर्वन्ति ते समयतः किञ्चित् चोरयित्वा दानं कर्तुं शक्नोति। एकः प्रश्नः सः एव अस्ति, संस्कृतक्षेत्रे एव कार्यं, संस्कृत नाम्ना एव रोटिकां खादन्ति, सेवां कुर्वन्ति। किन्तु ये विविधक्षेत्रीयाः सन्ति, यथा अस्माकं निकुलभाई अस्ति, कर्णावतीतः आगतवान्, सः मनोचिकित्सकः अस्ति। सः इदानीं किञ्चित् सेवां कर्तुम् आगतः। एकम् उदाहरणम्, अत्रापि बहवः सन्ति। तृतीयः एकः मार्गः अस्ति, वयं
संस्कृतक्षेत्रे किञ्चित् सेवां कुर्वन्तः अपरम् अस्माकम् आजीविकामपि कर्तुं शक्नुमः तर्हि अधिकं कार्यं भवति। यथा सङ्घटनं यदस्ति सङ्घटनं सहयोगं करोति वयं तत्रैव कार्यं कुर्मः। अहं मम उदाहरणं दातुम् इच्छामि। यदि कुत्रचित् विद्यालये यदि अहं कार्यं करिष्यामि तर्हि मम समयः विद्यालये एव आगमिष्यति। किन्तु अस्माभिः नूतनः प्रकल्पः कृतः तर्हि वयं सततं कार्यं कर्तुं समर्थाः स्मः। अर्थात् संस्कृत एव कार्यं, संस्कृत एव आजीविका। अतः बहुविधम् इदानीं चिन्त्यते, सङ्घटनं तत्र सहयोगं करोति। ક્યાંથી કાર્યરત છે આપણને ખબર છે. એ જે મહાત્માઓને 8 જણા જે હતા એમણે એક કાર્યની શરૂઆત કેવી રીતે કરી? એક નાની વાત કરીને પછી હું આપી દઉં છું માહિતી. અનન્યસ ચિંતયંતો મામ એ જના પરિપાસતે તેષાં સત્યમ ગીતાનો યોગ દશમો મહાલય. પાંડુરંગ શાસ્ત્રી આગળ પરમપૂજ્ય દાદાજી જાપાનથી પાછા આવતા હતા તે વખતે ઇન્ટરનેશનલ ડેટ લાઇન ઓળખતી વખતે મનમાં વિચાર કર્યો, મારી પાસે સાધનો નથી, મારી પાસે પૈસા નથી, મારી પાસે વ્યક્તિઓ નથી, હું કાર્ય કેવી રીતે કરી શકીશ? એ વખતે એમણે આ મંત્ર, ગીતાનો મંત્ર મનમાં યાદ રાખેલા. સિંહ છે એ ઘાસ ખાતો નથી, આપણને ખબર છે. આપણી અંદર ભગવાન છે, સાક્ષાત પરમેશ્વર શ્રી કૃષ્ણ છે. પછી એવી ચિંતા કરવાની કંઈ જરૂર નથી. મનની અંદર ભાવના હોવી જોઈએ, ઉચ્ચ ભાવના હોવી જોઈએ કે મારે સંસ્કૃતનું કાર્ય કરવું છે, સંસ્કૃતિ ઊભી કરવી છે, રાષ્ટ્ર ગુણવંતો વિશ્વ કાર્ય મારે કરવું છે. મોદી સાહેબ કેટલું કરી શકશે? એટલે હું ભૂખ્યો રહીશ પણ સંસ્કૃતિ મિટિંગમાં હું જઈશ, સાપ્તાહિક કેન્દ્ર ચલાવીશ, બાળ કેન્દ્ર ચલાવીશ, સંભાષણ શિબિર ચલાવીશ, ગીત શિક્ષણ કેન્દ્ર હું શરૂ કરીશ, તો આપણે ખરા કહેવાય. शुकोपि आशनं नाप्नोति राम नामेति जपः सद्विद्या यदि का चिन्ता वराको उदरपूरणे. सद्विद्या अस्ति तर्हि चिन्ता उदरपूरणे चिन्ता नास्ति. शुकापि राम वदति आहारं प्राप्नोति. एवं तु देवकार्यं कुर्मः, देवकार्यं दैविककार्यं कुर्मः, स्वयं चिन्तयति. कोऽपि संस्कृतकार्यं कुर्वतः जनः बुभुक्षितः अस्ति, कुत्रापि भारते पथे न दृष्टा. देवकार्यमस्ति, देवकार्यं करणीयम् इति विश्वासः परमात्मनः. मम मनसि एवमासीत्, अहं संस्कृतस्य अध्यापकः अस्मि, संस्कृत मम जीविका अस्ति. अहं संस्कृतार्थं जीवने किमपि पूर्वे न कृतवान्. विद्यालये यथा व्याख्यान इत्यादिकं तत् सर्वं करोमि, किन्तु संस्कृतस्य कृते मम मनसि किमपि न आसीत्. तो संस्कृतस्य कृते मया किं करणीयं, तो संस्कृतकार्यं करोमि. विद्यालये अन्यत्र न भवति, निस्वार्थकार्यं कुर्मः, तदा एव जीवने सन्तोषः भवति. अतः येषां हृदये संस्कृताग्निः अस्ति ते अत्र कार्यं कुर्वन्ति. धन्यवादः. वस्तुतः स्वर्गस्य वास्तविकता भिन्ना भवति, भूम्याः वास्तविकता अपि भिन्ना भवति. अतः वयम् एकवारं भूमिम् अवतीर्य अपि पश्यामः. आर्थिकम् आवश्यकं सर्वेषां कृते, परन्तु संख्यायाः यथा कोऽपि अन्तः नास्ति. एकं द्वे त्रीणि वयं वदामः, कोऽपि अन्तः नास्ति, अनन्ताः संख्याः भवन्ति. तथैव आवश्यकताः अपि अनन्ताः भवन्ति. यदि वयं वस्तुतः अनन्तायाः विषये अस्ति सः ज्ञातव्यः. मम कोशे 1000 रूप्यकाणि भविष्यन्ति, तदा 2000 अपि भवेयुः इति चिन्तयिष्यामि. यदि तत्र अस्माकं नियन्त्रणं भविष्यति तर्हि वयं संस्कृतकार्यं किञ्चित् अर्थसाधनं कृत्वा अपि कर्तुं शक्ष्यामः. अतः अस्माभिः कुत्र गन्तव्यमस्ति, अस्माकम् आर्थिकः स्तरः कियान् भवेत्, अस्माभिः स्वयं मर्यादा स्थापनीया. अतः महोदयस्य समीपे कार्यानमस्ति, मम गृहे भवेत् इति यदि अहम् अपेक्षां करिष्यामि तर्हि कार्यानमपि लघु भविष्यति, मया अग्रे कर्तव्यं भविष्यति, संस्कृतकार्यं तत्र भविष्यति. अतः अस्माकं साधनीयं किमस्ति तत् चिन्तयित्वा वयम् आर्थिकं प्रति अपि चिन्तयामः.
धन्यवादः महोदयस्य कथनमस्ति यानं नास्ति आदौ तु संस्कृतः समयः जायमानः अस्ति एकः कापि योजना अस्ति वा संस्कृतभारत्याः आगामिवर्षेषु संस्कृतभारती युवा मार्गदर्शनं किमपि सर्वे अपि कृष्णवर्णीयाः सामान्यतया सन्ति अतः युवापाक एव कार्यं कुर्वन्ति एव तत्र बहु तत्र चिन्तनं किमपि नास्ति वयं सर्वे मिलित्वा एव सर्वेषाम् आवश्यकता अस्ति बालकस्यपि आवश्यकता अस्ति ज्ञानवृद्धानामपि आवश्यकता अस्ति अस्माकमपि आवश्यकता अस्ति अतः एतादृशी पृथक् योजना इदानीं नास्ति किन्तु अत्र एकम् अहं वक्तुम् इच्छामि प्रवृत्तः भवति तस्य समीपे न भवति अतः तदनुगुणं चिन्तयितुं तु शक्यते चिन्तनं तन्नाम अस्माकं कार्यकर्तारः युवकार्यकर्तारः ये सन्ति ते तु सन्ति एव किन्तु वयं चिन्तयितुं तु शक्नुमः यतोहि विद्यालये पठनम् अनन्तरं कार्यम् अहं स्मरामि स्म यदा अहं महाविद्यालये पठामि स्म भाविमहोदयां प्रणान्त्यां यदा कार्यं कुर्मः स्म यदि 10:30 11 गृहं प्राप्नुमः तर्हि माता पृच्छति स्म स्वास्थ्यं सम्यक् अस्ति वा कारणं प्रतिदिनं महाविद्यालये अनन्तरम् अस्माकं डेरा आसीत् संस्कृतभारती कार्यालयः पाण्डि श्रीरेखाभवनं रात्रिपर्यन्तं तत्र कारणम् अन्यत् किमपि कार्यं न आसीत् पठनं पाठनं महाविद्यालये यदा पठन्तः आस्मः तदानीं महाविद्यालयः प्रचलत् आसीत् किन्तु अस्माकं शिबिराणि प्रचलन्ति स्म कारणम् अन्यः तु उद्योगः न आसीत् तस्मिन् समये अतः युवकाः अधिकं कार्यं सम्पादयितुं शक्नुवन्ति अतः वयं सर्वेपि तादृशान् कार्यकर्तॄन् यदि स्वीकुर्मः तर्हि कार्यवेगः वर्धते शक्तिः या अस्ति यूनां सा योग्यं दिशं गच्छति योग्यां दिशम् अस्तु यथा महाविद्यालये एवमपि वयं कर्तुं शक्नुमः दायित्वमपि दातुं शक्नुमः निश्चयेन योजनायामेव सर्वं भवेत् इति भारतीय तत्रैव सर्वम् आगच्छेत् प्रान्तः किमपि नास्ति वयं सङ्घटनम् अनुकूलं किमस्ति तत् दृष्ट्वा रीतिनीतं किमस्ति तत् दृष्ट्वा वयम् एतादृशी व्यवस्था चिन्तयितुं निश्चयेन शक्नुमः तत्र प्रान्तस्य एव भवतु एवमपि नास्ति जनपदे अपि भवितुम् अर्हति प्रान्ते अपि भवेत् जनपदे अपि भवेत् कुत्रापि भवितुम् अर्हति वयं कर्तुं शक्नुमः तत्र अनुमतिः स्वीकरणीया एवमपि नास्ति केवलं ध्यानं दातव्यम् एवं कुर्मः एवं प्रष्टव्यं तावदेव इदानीं भवताम् इच्छा अस्ति चेत् निश्चयेन कुर्वन्तु धन्यवादः निवारणाय किं कर्तव्यम् अहं तु श्वेतकेशी બે ઉપાય છે હું ઘરે કરતો એટલે એક વખતે હસી ખુશીનો અવાજ આવે છે એનું શું કારણ એવું કાંઈ નથી અમારે તમારા જેવું જ છે પણ મારી વાઈફ જ્યારે બેટન ચૂકવું મારે અને મને વાગે તો એ હસે ને ચૂકી જાય તો હું હસું અને બીજી તત્ર એકા ફોર્મ છે એટલે જ્યારે પણ જે પહેલા 5 વર્ષ એવું કે જય શ્રી કૃષ્ણ કેમ છો તમારા પપ્પાને પ્રણામ કહેજો ને આ એવું બધું પછી બીજા 5 વર્ષ ક્યાં છો ક્યાં ફરો છો પછી ડાયાબિટીસ આવે પછી શું ખાધું કોની જોડે બેઠા છો આવું બધું ચાલે તો એક દિવસે દરેકના જીવનમાં જે સુખના પ્રસંગો હોતા હોય પત્ની માની લો કે પિયર ગઈ ક્યાં છો એટલે આપણે કહીએ કે પહેલા તો શું હતું કે મંદિરમાં છીએ એવું બોલીએ એટલે કે ઘંટ સંભળાવો તો આવી રીતે પ્રશ્ન આવ્યો કે ક્યાં છો એટલે કહ્યું કે કિચનમાં શું વાત કરો રસોડામાં મિક્સરનો અવાજ સંભળાવો એટલે મિક્સરનો અવાજ સંભળાવો ખુશ નથી કે સાહેબ હું માનતો તો એવો આ માણસ છે ને માણસ તો વ્યવસ્થિત છે પછી લંચ સમયે ફોન કર્યો ક્યાં છો રસોડામાં છો મિક્સરનો અવાજ સંભળાવો તો મિક્સરનો અવાજ સંભળાવો ખુશ થઈ ગઈ સમજે 4-5 વખત ચેક કર્યું બરાબર છે આ તો આ બધીને હું ખોટું આવી રીતે માનતી નહીં કે આ માણસ બરાબર નથી પણ આ માણસ તો જોરદાર છે પણ ધીરે ધીરે 5-7 દિવસ થયા ને પછી પેલી તો એમ થયું કે હું પીએ વધારે
પછી એને લેન્ડલાઇન ઉપર ફોન કર્યો તો કામવાળી બાઈએ ફોન ઉપાડ્યો કેમ ચાલે છે બધું બરાબર ચાલે છે સાહેબ કેમ છે સાહેબ બરાબર છે પણ સાહેબને કંઈ રોગ થયો લાગે છે કેમ કે સવારે 6 વાગે જાય છે ને રાત્રે 12 વાગે આવે છે એવું કરે છે પણ શું રોગ છે કે રોગ કઈ નથી બેન પણ જ્યાં જાય ત્યાં મિક્સર લઈને જાય છે સો અધુના મિક્સર ફોન કર્યા परंपरा दर्शन शास्त्र परंपरा परंपरा इत्युक्ते पूर्वजानां कालतः या सततम् अविरामं प्रवहति सा परंपरा शास्त्र परंपरा तस्याः दर्शनम् एका शलाका सळि निश्चितः ग्रन्थः भवति तस्मिन् ग्रन्थे शलाकायाः प्रवेशः भवति सळि अथवा कोई पण એવું साधन तस्य प्रवेशः ग्रन्थे भवति तत्र यत् पृष्ठम् उद्घाटितं भवति निर्णायक ने जो पत्र खोला तस्मात् पत्रात् आरभ्य सः परीक्षार्थी भाषणस्य प्रारम्भं करोति सततं वदति घनपाठः साम्भळीने कदाचित् એવું લાગે एवं भविष्यति हो एकैकः शब्दः त्रिवारम् इत्युक्ते घन वयं वदामः वर्गमूल घनमूल त्रिवारं चतुर्वारमपि तस्य श्रवणं भविष्यति तथा घनपाठं वयं श्रोष्यामः अत्यन्तं परिश्रमसाध्यं कठिनमिति न वदामि किन्तु परिश्रमसाध्यं महतः परिश्रमस्य विषयः तदपि वयम् अद्यत्र पश्यामः तृतीयमेकम् अत्र ये प्रस्तुतिं करिष्यन्ति तत् स्थानम् अस्ति ब्रह्मर्षि संस्कृत महाविद्यालयः नडियाद ब्रह्मर्षि संस्कृत महाविद्यालय नडियाद इत्यस्य संस्थापकाः सन्ति परमादरणीयाः पद्मश्री डायर्भाई शास्त्री महोदयाः अहं वस्तुतः अत्यन्तं गौरवान्वितः अस्मि अहं स्वयमपि तस्य गुरुकुलस्य एकः छात्रः अद्य ते छात्राः अत्र प्रस्तुतिं कुर्वन्ति डायर्भाई शास्त्री महोदयस्य तत्र ब्रह्मर्षि संस्कृत महाविद्यालये अस्माकं प्रान्त अध्यक्षवर्याः प्रधानाचार्याः आसन् वर्तमानसमये डॉक्टर अमृतलाल भोगायता महोदयाः तत्र प्रधानाचार्याः सन्ति छात्रान् गृहीत्वा अस्माकं मध्ये श्रीमान् भद्रेश्वरी व्यास महोदयाः श्रीमन्तः अत्र उपस्थिताः सन्ति भद्रेश्वरी व्यास महोदयाः साहित्याचार्याः सन्ति भद्रेश व्यास महोदयानां विषये अपि अहं एकं वाक्यं वदामि यत् भवतां सर्वेषाम् आनन्दार्थं हास्यार्थं न भद्रेशभाई व्यास प्रभाते गृहपतिरूपेण जागरणं महोदयः तत्र अध्यापकः अस्ति किन्तु एकोऽहं बहुश्यामः महोदयः प्रभाते 5 वादने रेडियो तद् ध्वनियन्त्रं स्वीकृत्य प्रति प्रकोष्ठम् आगच्छति स्म और वहाँ वो सुब्बुलक्ष्मी का श्लोक बजता था उत्तिष्ठ उत्तिष्ठ गोविंद उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु तान्निपासके प्रत्येकं छात्रं गत्वा एवं गुरुजी पीडयति स्म किन्तु अस्तु गुरुजी उत्तिष्ठामि गुरुजी गतः पुनः अर्धघण्टानन्तरम् आगच्छति मित्राः दुष्टाः मादृशाः सुप्ताः भवन्ति तदा गुरुजी द्रोणीं स्वीकृत्य आगच्छति बाल्टी और आपको लगेगा बाल्टी उड़ेलते नहीं थे सः द्रोणीं तत्रैव स्थापयति पर्यङ्कस्य समीपे अनन्तरं दन्तगूर्जं स्वीकरोति पेस्ट् स्थापयति गोपाल भाई उत्तिष्ठतु दन्तधावनम् अत्रैव करोतु स्नानमपि अत्रैव करोतु मासद्वयार्थम् अनन्तरं निद्रां कर्तुं साहसं न भवति स्म तथा परिश्रमं कुर्वन्तः आसन् अस्माकं छात्राणां पृष्ठे निरन्तरं तो छात्राः अत्र उपस्थिताः सन्ति अहं प्रथमं निर्णायकत्वेन वस्तुतः अत्र स्पर्धा नास्ति भावप्रकाशजी निर्णायकत्वेन सः केवलं प्रश्नान् कर्तुम् अस्माकम् एकः सूत्रधारः अत्र अहं भावप्रकाश गान्धी महोदयं प्रार्थये भावप्रकाशजी कृपया मञ्चम् आगच्छतु निरोला महोदयाः अपि प्रार्थ्यन्ते कृपया मञ्चम् आयान्तु एतेषाम् अस्माकं सर्वेषां कार्यकर्तॄणां समक्षं तस्य निदर्शनं भवतु डॉक्टर मेहुलभाई भट्ट महोदयाः अपि प्रार्थ्यन्ते मेहुलभाई भट्ट महोदयाः अस्माकम् एतस्य अधिवेशनसमितेः कोषाध्यक्षाः सन्ति
महोदयस्य हस्ते स्यूतं दृष्ट्वा भवन्तः ज्ञातुं शक्नुवन्ति वस्तुतः कोषाध्यक्षाः सन्ति